अनात्मश्रीविगर्हणं शङ्कराचार्यः। लब्धा विद्या राजमान्या ततः किं प्राप्ता सम्पत् प्राभवाढ्या ततः किं भुक्ता नारी सुन्दरांगी ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् केयूराद्यैर्भूषितो वा ततः किं कौशेयाद्यैरावृतो वा ततः किं तृप्तो मृष्टान्नादिना वा ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् दृष्टा नाना चारुदेशास्ततः किं पुष्टाश्चेष्टा बन्धुवर्गास्ततः किं नष्टं दारिद्र्यादिदुःखं ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् स्नातस्तीर्थे जिह्नुजादौ ततः किं दानं दत्तं द्व्यष्टसङ्ख्यं ततः किं जप्ता मन्त्राः कोटिशो वा ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् गोत्रं सम्यक् भूषितं वा ततः किं गात्रं भस्माच्छादितं वा ततः किं रुद्राक्षादिः सद्धृतो वा ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् अन्नैर्विप्रास्तर्पिता वा ततः किं यज्ञैर्देवास्तोषिता वा ततः किं कीर्त्या व्याप्त्याः सर्वलोकास्ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् कायः क्लिष्टश्चोपवासैस्ततः किं लब्धाः पुत्राः स्वीयपत्न्यास्ततः किं प्राणायामः साधितो वा ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् अब्धिः पद्भ्यां लङ्घितो वा ततः किं वायुः कुम्भे स्थापितो वा ततः किं मेरुः पाणावुद्धृतो वा ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् क्ष्वेलः पीतो दुग्धवद्वा ततः किं वह्निर्दग्धो लाजवद्वा ततः किं प्राप्तः चारः पक्षिवत्खे ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् बद्धाः सम्यक् पावकाद्यास्ततः किं साक्षात् विद्धा लोहवर्यास्ततः किं लब्धो निक्षेपोञ्जनाद्यैस्ततः किं येन स्वात्मानैव साक्षात्कृतो भूत् येन स्वात्मानैव साक्षात्कृतो भूत् भूपेन्द्रत्वं प्राप्तमुर्व्यां ततः किं देवेन्द्रत्वं संभृतं वा ततः किं मुण्डीन्द्रत्वं चोपलब्धं ततः किं येन स्वात्मानैव साक्षात्कृतो भूत्
येन स्वात्मानैव साक्षात्कृतोऽभूत् मन्त्रैः सर्वः स्तम्भितो वा ततः किं बाणैर्लक्ष्यो वेधितो वा ततः किं कालज्ञानं चापि लब्धं ततः किं येन स्वात्मानैव साक्षात्कृतोऽभूत् येन स्वात्मानैव साक्षात्कृतोऽभूत् कामातङ्कः खण्डितो वा ततः किं कोपावेशः कुण्ठितो वा ततः किं लोभाश्लेषो वर्जितो वा ततः किं येन स्वात्मानैव साक्षात्कृतोऽभूत् येन स्वात्मानैव साक्षात्कृतोऽभूत् मोहध्वान्तः पेषितो वा ततः किं जातो भूमौ निर्मदो वा ततः किं मात्सर्यार्तिर्मीलिता वा ततः किं येन स्वात्मानैव साक्षात्कृतोऽभूत् येन स्वात्मानैव साक्षात्कृतोऽभूत् युद्धे शत्रुर्निर्जितो वा ततः किं भूयो मित्रैः पूरितो वा ततः किं योगैः प्राप्ताः सिद्धयो वा ततः किं येन स्वात्मानैव साक्षात्कृतोऽभूत् येन स्वात्मानैव साक्षात्कृतोऽभूत् धातुर्लोकः साधितो वा ततः किं विष्णोर्लोको वीक्षितो वा ततः किं शम्भोर्लोकः शासितो वा ततः किं येन स्वात्मानैव साक्षात्कृतोऽभूत् येन स्वात्मानैव साक्षात्कृतोऽभूत् यस्येदं हृदये सम्यगनात्मश्रीविगर्हणं सदोदेति स्वात्मा साक्षात्कारस्य भाजनम् अन्ये तु मायिकजगद्भ्रान्तिव्यामोहमोहितः न तेषां जायते क्वापि स्वात्मा साक्षात्कृतिर्भुवि।